ओम श्री परमात्मने नमः। विष्णु सहस्रनाम स्तोत्रम यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभु विष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभु विष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यांश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरेव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभुः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्ठा स्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभु तस्त्रिकुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतग्रहः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः। अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजशृणुर्भोजनं भोक्ता सह शृणुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः भूपेन्द्रो वामनः प्रांशुरमोघः शुचिर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वैद्यो वेद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमानमेयात्मा महादधिक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरिर्जिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विस्तृतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषसहस्रग्विवाचस्पतिरुदारधीः अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संभ्रमर्दनः। अहः संवर्तको वह्निरलिनो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभिद्भुः। सत्कर्ता सत्कृता साधुर्जन्धुर्नारायणो ररः असंख्येयो प्रमेयो
प्रमेयात्मा विशिष्ट सृष्ट कुक्षुचिः सिद्धार्थः सिद्ध संकल्पः सिद्धिदा सिद्धि साधनः वृषा हे वृषभो विष्णुर्विष्पर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः सुप्तसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैको रूपो बृहद्रूपः सुविष्टा प्रकाशनः ओजस्तेजोत्तुद्धरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुषद्विन्दुसरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनोलनः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगाति कृतियुवावर्तो नैको मायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजेत् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नौषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः पृथः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमर्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादेवः पुरन्दरः अशोकस्तारणस्तारः सूरः सौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षिर्वृद्धो विद्धात्मा महाक्षो गरुणध्वजः अतुलः सर्वो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो भुवः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परार्थी परमस्पष्ट तुष्ट पुष्ट शुभेक्षणः रामो विरामो विरजो मार्गो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोन्नर्थो महाकोशो महाभोगो महाधनः अनिर्वीर्णः सविष्टो भो धर्मयूपो महामखः नक्षत्रनिर्नक्षत्रे क्षमा क्षामा समीहनः यज्ञ इज्यो महेज्यश्च क्रतुः शत्रं शतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं शुभ्रता सुमुखः सूक्ष्मः सुघोषः सुकृतः सुरेत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः सोवसो व्यापी नैकात्मा नैककृतकृत् वत्सरो वत्सलो वत्सीरत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सतसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः भवस्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवो स देवभिद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमवो वृतपा सोमः पुरुषोत्तमः विनयोजयः सत्यसन्धो दासारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितिविक्रमः अम्भो निधिरनन्तात्मा महोदत्सयोऽन्तकः अजो महारः स्वाभाव्योजिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मादिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्यदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधा स्वाङ्गोजिता कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महामनाः भगवान् भगानन्दी वनमालीहराविधः आदित्यो ज्योतिरादित्यः सहस्रनिर्गतिसत्तमः सुधन्वाखण्डपरशुरदारुणो द्रवणप्रदः दिवि स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिषामासामगः साम निर्वाणं भेषजं भिषक् संन्यास कृक्षमा शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदा स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृक्षिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशा श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकश्रेयाश्रयः स्वक्षः शृङ्गः सतानन्दो नन्दिनी ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिक्षिण्ण संशयः उदीर्णः सर्वतः चक्षुरनिशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकाशोकनाशनः अर्चिष्मानर्जिता कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथा प्रद्युम्नो मितिविक्रमः कालनेमिनिहा वीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिका हरिः कामदेवः कामपालः कामेकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महागतिर्महायज्वा महायज्ञो महाहविः
स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तनमानयः मनोजवस्तीर्थकरो वसुरेवा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुवनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूर्यसेनो यदुश्रेष्ठा सन्निवासः सुयामुनः भूतावासो वासुदेवा सर्वासु निलयो नरः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता सतमूर्तिः सताननः एको नैकः सवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो धृताशीरजलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधयो धन्या सत्यमेधाधराधरः तेजो विशुद्धुद्धरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो विग्रहो नैकसङ्गो कृताग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नलाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो लीलः अमृतासो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः छत्रचित्तत्रुतापनः निग्रोधो दुम्बरो संस्थश्चाणूरान्ध्रिन्सूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरन्घ्यो चिन्त्यो भयकृद्भयनाशनः अरुण बृहत्कृशा स्थूलोर्गुणभिण्डुर्गुणो महान् अधृतः सुधृतः स्वास्या प्राग्वंशो वंशवर्धनः भारभृतकथितो योगी योगी स सर्वकामदः आश्रमः श्रवणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दम इदादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होरः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचुर्बुधभुग् विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुद्भुद्भोक्ता सुहृदो नैकजोऽग्रजः अनिलवीर्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः रौद्रः कुण्डली चक्रे विक्रम्युर्यतशासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणाक्षमराम्बरः विद्वत्तमो वीतभयः पुण्डश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तशिरजितमन्युर्भयापः चतुरस्सो गभीरात्मा विदुषो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मजन्मादिर् भीमो भीमपराक्रमः आधानो धाता पुष्पः सह प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्सस्त्वरिस्तारः सुपिता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञे यज्ञभुग् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः सृष्टाक्षितिशः पापनाशनः शङ्खभृन्नन्दिकी चक्री सार्गधन्वा गदाधरः रथाङ्गपाणिरुक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधो नमैते ॐ तत्सद इति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्या मानुशासनिके पर्वणि भीष्मयुधिष्ठिर संवादे श्री विष्णोर्दिव्य सहस्रनाम स्तोत्रम्। जो भी भक्त नित्य प्रति भगवान के इन सहस्रनाम स्तोत्र का पाठ करता है उसके संपूर्ण मनोरथ पूर्ण होते हैं। पुत्र की प्राप्ति होती है, धन वाले को धन की प्राप्ति होती है और विद्या वाले को विद्या की प्राप्ति होती है। जो भी व्यक्ति सकाम या निष्काम भाव से इस स्तोत्र का पाठ करता है उसके सभी मनोरथ भगवान की कृपा से पूर्ण होते हैं। सभी लोग नित्य प्रति इस स्तोत्र का पाठ करिए या सुनिए, उससे बहुत लाभ होगा। जीवन में परिवर्तन आपको समझ में आएगा। आप लोग कीजिए। धन्यवाद। जय श्री राधे।